अंतरावा भोज्यो देरसामृतं ब्रह्मभूर्भवच्चवरम् ईशानः सर्वविद्यानां ईश्वरः ब्रह्मादिर्ब्रह्मणादिर्ब्रह्मादिभूमे अस्तु सदादिभूम् अंदरू कूडा नमस्कारं चेस्तू चेप्पुकोंडि तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो षण्मुखः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमार धीमहि तन्नो दुर्गिः प्रचोदयात् वेदोक्त सुवर्ण दिव्य मंत्रपुष्पं समर्पयामि। कुడి చేతులుగా ప్రదక్షిణ చేయండి।